ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु रक्ताद्यर्थकप्रकरणं पठन्तः स्मः। अस्मिन् प्रकरणे अस्माभिः यद्यत् पठितं तद् इदानीम् अवलोक्यते। पञ्चमः पाठः अस्य प्रकरणस्य गतपाठः सम्पन्नः। तस्मिन् पञ्चमे पाठे तत्र सर्वादौ अस्माभिः सूत्रं पठितं पाण्डुकम्बलादिनिः इति। तेन पाण्डुकम्बल इत्यस्मात् शब्दात् तेन परिवृतः रथः इत्यस्मिन् अर्थे अस्माभिः इनि इति प्रत्ययः पठितः। पाण्डुकम्बली रथः इति उदाहरणम् अस्माभिः साधितम्। पाण्डुकम्बलशब्दस्य च विशिष्टः कश्चन अर्थः तत्र ग्रन्थकारेण उक्तः। पाण्डुकम्बलशब्दः राजास्तरणवर्णकम्बलस्य वाचकः इति। तत्र यद्यपि मध्वर्थीयेन एव अस्य अपेक्षितस्य अर्थस्य लाभः भवति स्म, परन्तु अणः बाधनार्थं यतः प्राग्दीव्यतोण इति तस्य क्षेत्रमस्ति, अणः क्षेत्रमस्ति इदम्, अतः तस्य बाधनार्थम् अत्र अयम् इनिः विशेषेण आरब्धः वर्तते इति तत्र अस्माभिः सिद्धान्तः दृष्टः। ततः परम् अस्मिन्नेव अर्थे तेन परिवृतः रथः इत्यस्मिन् एव अर्थे तत्र द्वैपवैयाघ्रादिम् इति सूत्रम् अस्माभिः पठितं। तत्र द्विपिनः विकारः द्वैपम् इति उदाहरणम् अस्माभिः साधितं। द्विपिनः विकारः द्वैपं, द्वैपेन परिवृतः रथः द्वैपः रथः भवति इति उदाहरणम् अस्माभिः साधितं। द्विपिनः विकारः द्वैपम् इति तु द्वैपः इति अर्थस्य, द्वैपः इति रूपस्य निर्माणाय अपेक्षितायाः प्रथमायाः प्रकृतेः रूपं किं द्वैपम् इति, द्वैप इति प्रकृतेः भवति। तेन परिवृतः रथः इत्यस्मिन् अर्थे अण इति अस्माभिः विस्तरेण तत्र रूपसिद्धिः कृतैव। ततः परं वैयाघ्रेण परिवृतः रथः वैयाघ्रः इति च तत्र अन्यद्रूपम् अस्माभिः पठितं। ततश्च तत्र अग्रिमं सूत्रं पठितम् अस्माभिः कौमारापूर्ववचने इति। तत्र कौमार इति शब्दः निपातितः। तत्र अर्थद्वयम् अपूर्ववचनशब्दस्य दृष्टम् अस्माभिः। नाम अपूर्वपतिः या कुमारी वर्तते तां कुमारीम् उपपन्नः यः भवति सः कौमारः भवति। अथवा तत्र अपूर्वपतिः कुमारी पतिम् उपपन्ना या भवति सा कौमारी भवति, कौमारी भार्या। एवञ्च पुल्लिङ्गे अत्र कौमारः इति रूपं साधितं, स्त्रीलिङ्गे अपि कौमारी इति रूपं, स्त्रीलिङ्गे अण्णन्तत्वात्, नाम अण्णन्तत्वम् अणप्रत्ययान्तता अत्र शब्दस्य निपातिता वर्तते विशिष्टे अर्थे। कस्मिन् अर्थे? अपूर्ववचने इत्यस्मिन् अर्थे। अतः प्रकृते प्रप्रत्ययान्तत्वात् स्त्रीलिङ्गे तत्र ङीपः प्रवृत्तिः भवति इत्यपि अस्माभिः तत्र पठितं। ततश्च तत्र अग्रिमं सूत्रम् अस्माभिः पठितं
तत्रोद्धृतममत्रेभ्यः इति। नाम कस्माच्चित् पात्रात् स्वीकृत्य कस्मिंश्चित् पात्रविशेषे उद्धृत्य निष्कासितं स्थापितम् अमत्रेभ्यः उद्धृतं। क्व उद्धृतं? तत्र उद्धृतं। तत्र नाम शरावे वा अथवा कस्मिंश्चित् पात्रविशेषे वा। उद्धरणं कुतः? अमत्रेभ्यः। अमत्राणि नाम तद् पात्रविशेषाः भवन्ति। तेभ्यः उद्धृत्य यस्मिन् येषु पात्रेषु तद् निष्कास्यते ते तत्र तादृशपात्रविशेषाः ये सप्तमीपदवाच्याः अत्र भवन्ति तेभ्यः उक्ते अर्थे तत्र यथाविहितः प्रत्ययः भवति। विशेषविधानाभावे अण एव भवति प्राग्दीव्यतोण इत्यनेन। अतः शरावे उद्धृतः शारावः ओदनः इति भवति। तत्र अर्थस्पष्टीकरणमपि कृतं यत् उद्धरतिः इह उद्धरणपूर्वकं निधाने वर्तते इति। नाम उद्धरणानन्तरं तत्र तस्य निधानम् अर्थात् क्वचित् स्थापनम् इति अर्थः अत्र उपसर्गपूर्वकस्य हृधातोः अस्माभिः अवगन्तव्यः। अतः शारावः ओदनः एषः अर्थात् कस्माच्चित् अमत्रात् स्वीकृत्य कस्मिंश्चित् शरावे स्थापितः ओदनः शारावः ओदनः भवति इति विशिष्टः अर्थः कश्चन तत्र अस्माभिः दृष्टः। एवं खलु? एवञ्च एषः कश्चन विशेषः अत्र दृष्टः। ततश्च एतावान् विषयः गतपाठे अस्माभिः पठितः। एवञ्च पञ्चमः अयं पाठः रक्ताद्यर्थकप्रकरणस्य सम्पन्नः। इदानीं वयं तत्र अग्रिमं षष्ठं पाठम् आदाय प्रवृत्तिं करिष्यामः रक्ताद्यर्थकप्रकरणस्य। गतपाठे तत्र पाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्। सास्मिन् पौर्णमासी इत्यतः प्राक् तत्र इत्यनुवर्तते इति। तत्र इत्यस्य इतः आरभ्य तत्रोद्धृतममत्रेभ्यः इतः आरभ्य तत्र इत्यस्य अनुवर्तनं क्व यावत् भवति अग्रे इति स्पष्टतार्थम् उक्तम्। तत्र इदानीम् अग्रिमं सूत्रं पठनीयम् अस्ति। अग्रिमं सूत्रं वर्तते स्थण्डिलाच्छैतरिव्रते इति। तत्र स्थण्डिलात् इति पञ्चमी विभक्तिः एकवचनं च अस्ति। शैतरि इत्यत्र सप्तमी विभक्तिः एकवचनम् अस्ति। व्रते इति सप्तमी विभक्तेः एकवचनम् अस्ति। स्थण्डिलात् इति पञ्चम्यन्ते पदे मूलशब्दः अस्ति स्थण्डिला। शैतरि इत्यत्र मूलशब्दः वर्तते शैतृ। शीं शयने इति धातोः त्रिच् प्रत्ययान्तः शब्दः भवति शैतृ। तस्य सप्तमी विभक्तेः एकवचने शैतरि इति प्रयोगः भवति। ततः व्रते इति व्रतशब्दस्य सप्तमी विभक्तेः एकवचनान्तः प्रयोगः भवति। प्रकृतसूत्रं प्रति तत्रोद्धृतममत्रेभ्यः इत्यस्मात् सूत्रात् तत्र तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च। नाम तद्धिताः इत्यादयः अधिकाराः तु भिन्नाः। तत्रोद्धृत इति सूत्रात् तु तत्र इत्येव अनुवर्तते इत्यर्थः। तत्र कथयति व्याख्याता किम् इति पश्यामः। स्थण्डिलशब्दात् सप्तम्यन्तात् शयनकर्तरि वाच्ये प्रत्ययः स्यात् इत्यर्थः। नाम
तत्र सूत्रार्थः नोक्तः स्पष्टत्वात् नोक्तः स्यात्। यस्य पदस्य अनुवर्तनमत्र अपेक्षितं तस्य एव विषये तत्र ग्रन्थकारेण उक्तं। किमुक्तं मूले पश्यन्तु। तत्र इत्येव नाम तत्र इत्येव अनुवर्तते अत्र इत्यर्थः। अतः तत्र सूत्रार्थः इत्थं सम्पद्यते। स्थण्डिलशब्दात् शब्दः तु स्थण्डिलः एव अपेक्षितः। सप्तम्यन्तात् सः शब्दः कीदृशः? स्थण्डिलशब्दः सप्तम्यन्तः अपेक्षितः खलु। व्रतनिमित्तकशयनकर्तरिवाच्ये नाम तत्र शयनस्य कर्ता नाम तस्मिन् स्थण्डिले यः शयनस्य कर्ता अस्ति सः कर्ता तत्र वाच्यः स्यात्। नाम शयनकर्तुः अर्थः तत्र नाम तत्र शयनस्य कर्ता यः वर्तते तत्र किञ्चन व्रतं गम्यमानं स्यात्। व्रतं नाम आचारविशेषः अथवा अनुष्ठानविशेषः। तादृशे अर्थे गम्यमाने तत्र प्रत्ययः भवति। उदाहरणे इतोपि स्पष्टता भविष्यति। तत्र मूले कथयति ग्रन्थकारः पश्यन्तु। समुदायेन चेत् व्रतं गम्यते इति। नाम प्रकृतिप्रत्यययोः समुदायेन यदि व्रतार्थः गम्यमानः भवति तदा। अतः तदेव सप्तम्यन्तं प्रातिपदिकम् अत्र अपेक्षितम् अस्ति। समीचीनं। तच्च स्थण्डिलशब्दनिष्पन्नं सप्तम्यन्तम् अपेक्षितं। स्थण्डिलशब्दात् सप्तम्यन्तम् अपेक्षितम् इत्यर्थः। तत्र विग्रहं पश्यन्तु। आदौ उदाहरणं दृष्ट्वा आगच्छामः। ततः पुनः सूत्रार्थस्य अथवा सूत्रे विद्यमानानां शब्दानां चिन्तनं यदि क्रियते तर्हि विषयः स्पष्टतां याति। विग्रहं पश्यन्तु। स्थण्डिले शेते। स्थण्डिलो भिक्षुः। स्थाण्डिलो भिक्षुः। तर्हि तत्र स्थण्डिले शेते इति अत्र विग्रहः करिष्यते। अस्मिन् विग्रहे स्थण्डिल इति शब्दात् स्थण्डिले शेते इति वा अथवा स्थण्डिले शयितुं व्रतं यस्य तादृशस्य भिक्षोः तादृशः सः भिक्षुः स्थाण्डिलः भिक्षुः भवति। सम्यक्। तर्हि तत्र स्थण्डिल इति शब्दात् आदौ स्थण्डिल इत्यस्य शब्दस्य अर्थः अपि ज्ञातव्यः। भवद्भिः ग्रामेषु वटवृक्षस्य अधः वा अथवा तत्र अश्वत्थवृक्षस्य अधः वा अथवा अन्यस्य कस्यचित् वृक्षस्य अधः वा उपवेष्टुं स्थानविशेषः निर्मितः भवति। सः स्थानविशेषः दृष्टः स्यात्। हिन्दीभाषायां चबूतरा इति कथयन्ति। नाम तस्य चतुष्कोणः भागविशेषः सः भवति। ईष्टिकाभिः वा पाषाणखण्डैः वा निर्मितः भवति। तत्र उपवेष्टुं वा पूजां कर्तुं वा अथवा तत्र उपविश्य किमपि अनुष्ठानादिकं ध्यानं प्राणायामादिकं कर्तुं जनाः कथञ्चिदपि आगत्य तत्र स्वकीयं कार्यं कर्तुं शक्नुवन्ति इति एतेन तत्र उद्देश्येन तन्निर्मितं भवति। तत् स्थण्डिलम् इत्युच्यते। तर्हि यः भिक्षुः तादृशं व्रतं धरति अथवा तादृशं व्रतं स्वीकरोति। व्रतं नाम तदेव धर्मशास्त्रेण विहितानि तत्र तपोमयानि कर्माणि प्रायश्चित्तरूपाणि अथवा परोपकाररूपाणि। प्रायश्चित्तकरणाय वा परोपकारकरणाय वा
तेषां तत्र नाम पालनं व्रतम् इत्युच्यते। उपवासः वा अथवा अन्यविध यः कोऽपि नियमविशेषः यः अस्माकं कृते वेदादिसच्छास्त्रैः निर्दिष्टः भवति तद् व्रतम् इत्युच्यते। अतः स्थण्डिले शेते अथवा स्थण्डिले शयितुं यस्य व्रतं, मया तु स्थण्डिले एव शयनं कर्तव्यं। तत्र ग्रीष्मर्तुः भवतु वा अथवा शीतर्तुः भवतु वा कस्मिंश्चिदपि काले अहं स्थण्डिले एव अत्रैव शयनं करिष्यामि इति एतादृशं व्रतं येन भिक्षुणा आचरितं भवति सः भिक्षुः स्थाण्डिलः भिक्षुः भवति। तर्हि एतस्मिन् अर्थे प्रकृते स्थण्डिल इति शब्दात् अणप्रत्ययः आदिवृद्धिः। स्थ इत्यत्र थकारोत्तरवर्ती यः अकारः तस्य स्थाने आ इति वृद्धिवर्णः। स्थाण्डिल अ भत्वात् अलोपः स्थाण्डिल् अस्थाण्डिला मेलनेन स्थाण्डिल् सुप्रत्यये सति मेलनेन स्थाण्डिलः इति रूपं भवति। सम्यक्। तर्हि अत्र किमुक्तवान्, मूले किमुक्तवान् पश्यन्तु, समुदायेन चेत् व्रतं गम्यते इति। नाम तत्र प्रकृतिप्रत्यययोः समुदायद्वारा व्रतविशेषः तत्र यदि गम्यमानः भवति, व्रतविशेषस्य आचरणार्थः यदि गम्यमानः भवति तर्हि तत्र अयं प्रत्ययः भवति। इदानीं सूत्रं पश्यन्तु, भवतां स्पष्टता भविष्यति। स्थण्डिलात् अर्थात् स्थण्डिल इति शब्दात्, परन्तु कीदृशात् स्थण्डिल इति शब्दात्? सप्तम्यन्तात्। कुतः? यथा तत्रोद्धृतमत्रेभ्यः इत्यतः तत्र इत्यस्य अनुवर्तनम् अस्ति। कदाचित् भवन्तः एवं शङ्काम् अत्र न कुर्युः, स्थण्डिलात् इति पञ्चम्यन्तं दृश्यते, अतः इदं प्रथमं पदं वर्तते सूत्रे, अतः पञ्चम्यन्तादेव विग्रहे तत्र प्रत्ययोत्पत्तिः भविष्यति। न, यदि गतसूत्रात् तत्र इत्यस्य अनुवर्तनम् अत्र न स्यात् तर्हि पञ्चम्यन्तात् स्थण्डिलशब्दात् अस्माभिः प्रत्ययः वक्तुं शक्यते स्म। परन्तु गतसूत्रात् अस्माकं तत्र इति सप्तम्यन्तद्योतकं पदम् अत्र आगच्छद्वर्तते। अतः तेन सह अन्वयसम्बन्धेन अत्र एतादृशः अर्थः आगच्छति, स्थण्डिल इति सप्तम्यन्तात् शब्दात् इति। अत एव तत्र विग्रहे अपि स्थण्डिले शेते इति कथयामः, न तु स्थण्डिलात् शेते इति कथयामः। एवं खलु? अतः अनुवृत्तिवशात् तत्र एतादृश्यः व्यवस्थाः ज्ञातव्याः भवन्ति। अनुवर्तनञ्च व्याख्यानात्, व्याख्यानञ्च शब्दानां स्थितिं गतिं वा दृष्ट्वा इति तत्र इदानीं सूत्रार्थम् अपि पश्यन्ति तर्हि तत्र इतोपि स्पष्टता भविष्यति। यः सूत्रार्थः व्याख्यात्रः कृतः किं कथयति? स्थण्डिलशब्दात् सप्तम्यन्तात् व्रतनिमित्तकशयनकर्तरि वाच्ये। व्रतनिमित्तकं यत् शयनं वर्तते तत् शयनस्य यः कर्ता वर्तते, शयनं व्रतनिमित्तकं खलु, नाम तेन तादृशं व्रतम् आचरणीयं यत् स्थण्डिले एव शयनं कर्तव्यं। तादृशं व्रतं च किमर्थं? शरीरस्य इन्द्रियाणाञ्च साधनाय। सा साधना का? नाम तद् इन्द्रियनिग्रहाय, भक्तिमार्गे उपासनामार्गे अग्रे गमनाय। तथा भिक्षवः अथवा सन्न्यासिनः व्रतम् आचरन्ति स्म। यतः सन्न्यासिधर्मः क्लिष्टः धर्मः भवति, तत्र इन्द्रियनिग्रहार्थं बहुविधप्रयासः कर्तव्यः भवति। ब्रह्मचर्यं मुख्यं भवति। ब्रह्मचर्यपालनञ्च सारलं सामान्यं कार्यं न भवति। तदर्थं भूमौ शयनं, सुखानां त्यागः,
सर्वदा कर्मणि एव आत्मनः व्यापारः इति एतादृशाः तत्र नाम विशेषाः पालनीयाः भवन्ति। अतः तेषु एव विशेषेषु इदमपि एकं व्रतं भवति। अतः शयनस्य तादृशशयनकर्तरिवाच्ये प्रत्ययः स्यात्। स च प्रत्ययः यथा विहितत्वेन अर्थात् अणः अधिकारत्वेन प्रकृते विशेषाभावे अणः एव प्रवृत्त्या नाम अण एव भवति, तस्य प्रवृत्त्या स्थाण्डिलः इति रूपं सिद्धं भवति इति अर्थः। इति कश्चन विशेषः एतत् सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति संस्कृतं भक्षाः इति। तत्र उच्यते संस्कृतम् इति प्रथमान्तं पदम्, अर्थात् पदपरिचयः उच्यते इत्यर्थः। संस्कृतम् इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं। भक्षाः इति अपि इति प्रथमाविभक्तेः बहुवचनान्तः प्रयोगः वर्तते। भक्षणीयः यः पदार्थः भवति, भक्ष्यते यः पदार्थः सः भक्षः इत्युच्यते। बहुवचने भक्षाः इति भवति। प्रकृतसूत्रं प्रति तत्र उद्धृतममत्रेभ्यः इत्यस्मात् तत्र इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, एतत् सर्वमपि अत्र अनुवर्तते। व्याख्यातारं पश्यामः। भक्ष्यन्ते इति भक्षाः नाम येषां भक्षणं क्रियते ते भवन्ति भक्षाः। कर्मणि घञ् नाम अत्र कर्मार्थे घञ् प्रत्ययः अस्ति। सम्यक् अत एव भक्ष्यन्ते भक्षाः इति व्युत्पत्तिः सिद्ध्यति। कर्मार्थे घञ् प्रत्ययः यदा विधीयते, अथवा तथा व्युत्पत्तिः अत्र अस्ति, अतः कर्मार्थे घञ् प्रत्ययः विधीयते। यतः प्रयोगः आदौ व्याकरणम् अनन्तरम्। कर्मणि घञ् विधानं तु कृत्सु पठिष्यते। ततः अग्रे कथयति तत्र इत्यनुवर्तते, नाम तत्र इत्यस्य पदस्य अनुवर्तनम् अत्र भवति इत्यर्थः। तदा सप्तम्यन्तादिति अर्थात् सूत्रार्थं कथयति। सूत्रार्थं पश्यन्तु। सप्तम्यन्तात् इति अर्थः कुतः लब्धः? तत्र इत्यस्य अनुवृत्त्या लब्धः। कथयति सप्तम्यन्तात् अण स्यात् संस्कृते अर्थे। संस्कृते नाम परिष्कृते अर्थे। परन्तु एतावता एव अर्थः पूर्तिं न गतः। अग्रे कथयति यत् संस्कृतं भक्षाश्च ते भक्षाः चेत् ते स्युः। नाम यत्किमपि अस्माभिः संस्कृतं यस्य परिष्कारः कृतः, एवं खलु, तत्र यस्य पदार्थविशेषस्य परिष्कारः कृतः सः पदार्थविशेषः भक्षः यदि स्यात्, अथवा येषां संस्कारः कृतः, यानि संस्कृतानि सन्ति, अथवा ये संस्कृताः सन्ति, यवाः वा अथवा माषाः वा अथवा ये केऽपि वा, ते भक्षाः यदि स्युः, नाम तेषां भक्षणं यदि क्रियते अस्माभिः, तर्हि संस्कृतस्य पदार्थस्य, संस्कृतस्य अर्थात् परिष्कृतस्य पदार्थस्य भक्षणं यदि क्रियते, तर्हि तादृश संस्कृतस्य पदार्थस्य भक्षणपरस्य अर्थं वक्तुं तत्र सप्तम्यन्तात् प्रातिपदिकात् अणप्रत्ययः भवति। प्राग्दीव्यतोण इति
अधिकारात्। समीचीनम्। अतः तत्र उच्यते व्याख्याता किं कथयन्नस्ति तत् पश्यामः। एकवचनं बहुवचनं च सामान्याभिप्रायम्। तत्र जात्याख्यायाम् एकस्मिन् बहुवचनमन्यतरस्याम् इत्युक्तेः इति अभिप्रेत्याह इति यत् संस्कृतं भक्षाश्च ते स्युः इति, नाम मूले सूत्रार्थं पश्यन्तु, अथ सूत्रं मूलतः सूत्रमेव पश्यन्तु। संस्कृतं भक्षाः कथं विशेषविशेषणभावः स्यात्? अयं तु विचित्रः एव प्रयोगः श्रूयमाणः वर्तते। कः अभिप्रायः अत्र? संस्कृतम् एकवचने अस्ति, पुनश्च नपुंसकलिङ्गे वर्तते। भक्षाः बहुवचने अस्ति, पुनश्च बहुवचने वर्तते। पुल्लिङ्गे अस्ति, पुनश्च बहुवचने वर्तते। का एषा व्यवस्था अथवा कीदृशी एषा व्यवस्था इति जिज्ञासा जायते। एवं खलु? तर्हि कथम् अस्मिन् स्थले समन्वयनं कर्तव्यम् इति चेत् तदर्थं कथयति किम्? एकवचनं बहुवचनं च सामान्याभिप्रायम्, अर्थात् सूत्रकारेण अत्र किं वक्तुम् इष्टं वर्तते, नाम एकवचनम् अपि, नाम यस्य संस्कारः द्रव्यस्य क्रियमाणः वर्तते अथवा पदार्थस्य यस्य संस्कारः परिष्कारः क्रियमाणः वर्तते तस्मै एकवचनमपि प्रयोक्तुं शक्यते, अपि च बहुवचनमपि प्रयोक्तुं शक्यते। सः संस्क्रियमाणः पदार्थः नपुंसकलिङ्गे अपि भवितुमर्हति, नपुंसकलिङ्गे अपि भवितुमर्हति इति एतद् वक्तुकामः, एतां व्यवस्थां वक्तुकामः अथवा स्मारयितुकामः सूत्रकारः तथा एकवचनं बहुवचनं च लिङ्गभेदेन उक्तवान्। अतः तदेव किं कथ्यते, जात्याख्यायाम् एकस्मिन् बहुवचनम् इति इत्युक्तेः इति अभिप्रेत्याह, नाम जात्याख्यायाम् एकस्मिन् बहुवचनमन्यतरस्याम् इति समासेषु यः नियमः अस्माभिः पठितः, तेन जात्यां जातिविवक्षायाम् अथवा जातिकथने एकवचनस्यापि प्रयोगः भवितुमर्हति, बहुवचनस्यापि प्रयोगः भवितुमर्हति इति पूर्वं पठितमेव। तां व्यवस्थां स्मारयितुं प्रकृते संस्कृतं भक्षाः इति वचनव्यत्यासेन प्रयोगं कृतवान्। यद्यपि अस्मादृशाः लोके यदि एवं रीत्या प्रयोगं तत्र कुर्युः तर्हि तस्य कदाचित् साधुत्वं न स्यात्, परन्तु अत्र ऋषेः कश्चन विवक्षाविशेषः अस्ति यश्च अस्माभिः एवं रीत्या अवगन्तव्यः भवति। समीचीनम्। अधिकम् उदाहरणेषु स्पष्टं भविष्यति। संस्कृतम् इत्यस्य अर्थः अत्र संस्कारः इति गृह्यते। तर्हि कः नाम संस्कारः तत्र कथयति। संस्कारो नाम पाकादिना गुणविशेषाधानम् इति। पाकद्वारा विशिष्टस्य गुणस्य आधानं स्थापनं कस्मिंश्चित् द्रव्ये सः संस्कारः इत्युच्यते। यथा तण्डुलः अस्ति, साक्षात् न भुज्यते, पात्रे स्थाप्यते, पच्यते, भर्ज्यते, तस्य संस्कारविशेषः क्रियते। ततः तदस्माभिः भुज्यते। तत्र उदाहरणं पश्यन्तु। भ्राष्ट्रे संस्कृताः भ्राष्ट्राः यवाः इति। यवः कश्चन धान्यविशेषः। लोके अद्यत्वेपि सः दृश्यते, परन्तु विशेषेण तावत् वैदिकानां गृहे दृश्यते अथवा ग्रामेषु दृश्यते। गोधूमवदेव किञ्चन धान्यं भवति तत्। अतः तादृशधान्येन तत्र नाम तादृशस्य धान्यस्य साक्षात् भक्षणं कुर्यामः वा न खलु?
तद् स्वीकृत्य भ्राष्ट्रेषु अथवा भ्राष्ट्रे, भ्राष्ट्रं नाम पात्रविशेषः, कटाहः यथा भवति खलु तादृशः, यस्मिन् भर्जनं क्रियते, बीजानां भर्जनं क्रियते। बीजानि स्थापयामः तदा चट् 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 पट् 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 एतादृशः शब्दः आगच्छति खलु, उष्णे पात्रे स्थापयामः, तादृशपात्रविशेषः तत्र भ्राष्ट्रः इत्युच्यते। तर्हि तस्मिन् भ्राष्ट्रे संस्कृताः नाम संस्कारं प्रापिताः। संस्कारो नाम तेषां परिष्कारः। तानि बीजानि साक्षात् भोक्तुं योग्यानि न भवन्ति, स्वादयुक्तानि न भवन्ति, अथवा तेषां कठोरता भवति, साक्षात् भोक्तुं न शक्यते। अतः भ्राष्ट्रे अर्थात् पात्रविशेषे तेषां बीजानाम् आदौ भर्जनं क्रियते, भर्जनानन्तरं तत्र कश्चन संस्कारविशेषः उत्पाद्यते। तेषु मृदुत्वं वा स्वादुत्वं वा एवं रीत्या उत्पाद्य ततः परं तद्भुज्यते। अतः प्रकृते भ्राष्ट्रे तेषां संस्कारः जायमानः अस्ति इति कृत्वा, भ्राष्ट्रे ते संस्कृताः सन्ति इति कृत्वा, भ्राष्ट्र इति शब्दात् भ्राष्ट्रे इति सप्तम्यन्तं कुतः ज्ञायते? तत्र इति यद् अनुवृत्त्या लभ्यते। भ्राष्ट्रे संस्कृताः अर्थात् परिष्कृताः भ्राष्ट्राः यवाः भवन्ति इति। तर्हि तत्र भ्राष्ट्र इति शब्दात् अणप्रत्ययः, पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृद्धिः। भ्राष्ट्र रेफोत्तरवर्तिनः अकारस्य लोपः, भ्राष्ट्र बहुवचने जस् प्रत्यये सति पूर्वसवर्णे दीर्घे च सति भ्राष्ट्राः यवाः इति रूपं सिद्ध्यति। एवमेव यदि वयं कटाहे एतेषां यवानां, कटाहः नाम पात्रविशेषः, कटाहे एतेषां यवानां भर्जनं कुर्मः, तर्हि एते यवाः काटाहाः यवाः इति वक्तुं शक्यते। स्थाल्यां भर्जनं यदि कुर्मः तर्हि स्थालाः यवाः एवं वक्तुं शक्नुमः। शरावे भर्जनं कुर्मः, यद्यपि शरावे भर्जनं न क्रियते, भ्राष्ट्रे एव क्रियते, तथापि तस्मिन् भर्जनं कुर्मः तर्हि शारावाः यवाः इति वा, नाम यस्मिन् भर्जनं क्रियते तद्वाचकात् शब्दात् तत्र संस्कृतं भक्षाः इत्यस्मिन् अर्थे प्रत्ययः भवति। परन्तु तत्र चिन्तनीयं, स्मर्तव्यं च यत् तेषां भक्षणम् अपि क्रियमाणं स्यात्। तादृशः पदार्थः यस्य भक्षणं न क्रियते तस्य भर्जनं यदि क्रियमाणम् अस्ति प्रयोजनान्तराय, तर्हि तत्र एतत् प्रत्ययव्यवस्था न भवति इत्यर्थः। तत्र अग्रे कथयति अष्टकपाल इति। उदाहरणान्तरं प्रस्तौति। किम्? अष्टसु कपालेषु संस्कृतः अष्टकपालः पुरोडाशः, अष्टाकपालः पुरोडाशः इति उदाहरणमस्ति। कथयति व्याख्याता, तद्धितार्थ इति समासः। इदम् उदाहरणम् अस्माभिः पठितम् अस्ति। भवन्तः तत्र यदि नाम तत्पुरुषसमासप्रकरणं पश्यन्ति, तत्र अस्माभिः एकं सूत्रं पठितमासीत्। आन्महतः समानाधिकरण जातीययोः इति। तत्र आत्वविधायकम् एकं वार्तिकं पठितमासीत्, भवन्तः स्मरेयुः। अष्टनः कपाले हविषी इति वार्तिकं पठितमासीत्। अतः तत्र अस्माभिः इदं रूपं साधितमासीत्। किम्? अष्टाकपालः। तत्र वयम् एतस्य रूपसिद्धिं कृतवन्तः स्मः। तत्र यदि पश्यामः व्याख्यायां, तर्हि समग्रापि रूपसिद्धिः लप्स्यते, भवतां स्मरणं च भविष्यति। अतः अवश्यं तत्स्थानं गत्वा भवन्तः पश्यन्तु। तत्र पश्यन्तु, इत्थं विग्रहः
कृतः आसीत्। कपाले उत्तरपदे नाम तत्र कथं विग्रहः क्रियते, अष्टसु कपालेषु संस्कृतः पुरोडाशः, एवं रीत्या विग्रहः क्रियते। तत्र अष्टन् सुप कपालसुप इति अलौकिकविग्रहः। ततः समासः केन, तद्धितार्थोत्तरपदसमाहारे इत्यनेन, तद् अधुना अत्र यत् सूत्रं स्मारितं तेन समासः भवति। तद्धितार्थे द्विगुसमासः भवति। संस्कृतं भक्षाः इत्यनेन अण भवति। अष्टन अण द्विगोर्लुग्नपत्ये इत्यनेन तस्य अणः लुक् भवति। अष्टन् इत्यत्र यः नकारः वर्तते तस्य तेन वार्तिकेन, केन वार्तिकेन, अष्टनः कपाले हविषी इति वार्तिकेन आत्वं भवति। तस्य वार्तिकस्य तत्र अर्थः अपि अस्माभिः पठितः आसीत्। कपाले उत्तरपदे हविषिवाच्ये अष्टनः आत्वं वक्तव्यम् इत्यर्थः। अतः तत्र आत्वे सति अष्टाकपालः इति तत्र अस्माभिः प्रयोगः कृतः आसीत्। अष्टसु कपालेषु संस्कृतः पुरोडाशः इति विषये। पञ्चसु कपालेषु संस्कृतः पुरोडाशः, सः तु पञ्चकपालः एव। तत्र द्विगोर्लुग्नपत्ये इत्यत्र पठितमासीत् तदुदाहरणं, तदपि स्मरन्तु। तत्र आत्वविषयः नास्ति, तत्र पञ्चाकपालः इति न भ्रमितव्यं, तत्तु पञ्चकपालः इत्येव। परन्तु अष्टनविषये तत्र आत्वं क्रियते। अतः तद् किञ्चित् जागरूकतया स्मर्तव्यं सम्यक्। अतः अष्टाकपालः इति प्रयोगः पूर्वं व्याख्यातः इति कृत्वा अत्र पुनः उक्तः, तावदेव। अत्र इतोपि विशेषः कश्चन एकेन प्रत्युदाहरणेन प्रतिपाद्यमानः अस्ति अस्माकं व्याख्यात्रा। किं कथयति, भक्षाः इति किं नाम, भक्षाः इति तत्र कुतः उच्यते, संस्कृतम् इत्येव कुतः न उच्यते? नाम अस्माभिः अर्थः दृष्टः खलु। नाम संस्कृतः यः पदार्थः तस्य सः भक्षणपरः अपि स्यात्, नाम तस्य भक्षणं तत्र भवेत्, नाम भक्षणाय तस्य संस्कारः भर्जनादिपरः संस्कारः जातः स्यात्। यदि भक्षणं तस्य न भवति तर्हि तु तत्र अयं प्रत्ययः न भवति। तत्र प्रत्युदाहरति, पश्यन्तु, पुष्पपुटे संस्कृतं वस्त्रम् इति। पुष्पपुटे नाम पुष्पस्य पुटं किमपि स्यात्, तथा औषधभूतं किमपि पुष्पं स्यात्, तस्मिन् तस्य पुष्पस्य पुटे नाम पल्लवविशेषे, पत्रविशेषे किमपि वस्त्रं स्थापितं, किन्निमित्तं, संस्काराय। तस्य संस्कारः कः तस्य वस्त्रस्य? तद्वस्त्रं सुगन्धयुक्तं जायेत, सुगन्धितं तद् पुस्तकं तद्वस्त्रं भवेत् इत्येव तस्य संस्कारः, अथवा शुद्धीकरणं भवेत् इत्येव तस्य संस्कारः। राज्ञे समर्पणीयम् अथवा देवाय समर्पणीयं। देवः नाम कश्चन तपस्वी, त्यागी, विद्वान् जनः, तस्य कृते सुगन्धयुक्तं वस्त्रं समर्पणीयम्। अतः तस्य संस्कारः नाम तत् वस्त्रं संस्कृतं भवेत्, तदर्थं तत् पुष्पपुटे स्थाप्यते सत्यं, परन्तु तद् वस्त्रं न भक्षम्, अर्थात् तस्य वस्त्रस्य वयं किं भक्षणं कुर्मः वा? न खलु, तस्य भक्षणं न क्रियते। भक्षणार्थं नाम तस्य वस्त्रस्य भक्षणं न क्रियते इति कृत्वा तत्र अयम् अणप्रत्ययः अपि न भवति। अतः यदि सूत्रे भक्षाः इति पदं नोच्येत तर्हि पुष्पपुटे संस्कृतं वस्त्रं पौष्पपुटम् इति अनिष्टः प्रयोगः स्यात्। तादृशाः प्रयोगाः न भवेयुः। भक्षणार्थस्य पदार्थस्य
कथनाय एव तस्य अस्य नाम सूत्रस्य प्रवृत्तिः भवेत्। नैव, भक्षणार्थस्य पदार्थस्य संस्कारार्थे एव अस्य सूत्रस्य प्रवृत्तिः भवेत् इति एतदर्थं तत्र सूत्रे भक्षाः इत्युच्यते। सम्यक्। इति तत्र कश्चन विशेषः एतत् सूत्रगतः अस्माभिः अत्र पठितः। अग्रे सूत्रं पठनीयं शूलोखाद्यत् इति। तत्र पदच्छेदः आदौ द्रष्टव्यः। शूलोखात् इति पञ्चमी विभक्तेः एकवचनं भवति। यत् इति प्रथमा विभक्तेः एकवचनं भवति। तत्र शूलञ्च उखा च शूलोखम् इत्युच्यते। समाहारद्वन्द्वः अस्ति, तस्मात् शूलोखात् इति। यत् इति विधीयमानः प्रथमान्तः अथवा विधीयमानं प्रथमान्तं पदम् अस्ति। नाम यत् इति प्रत्ययः एतेन करिष्यते। अपवादः एषः प्रत्ययः अणः, प्राग्दीव्यतोणः अपवादः एषः। किं कथयति व्याख्याता? समाहारद्वन्द्वात् पञ्चमी। सम्यक्, तदस्माभिः दृष्टमेव। तत्र इति संस्कृतभक्षाः इति चानुवर्तते इति कथयति। अपि च तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि अनुवर्तते इत्यर्थः। तर्हि मूले तु केवलमिदमेव उक्तम्, अणोपवादः नाम तदेव प्राग्दीव्यतोण् इति यदुक्तं तस्य अणः अयम् अपवादः इत्येव उक्तम्। तस्य अणः अयम् अपवादः इति उक्तं मूले। सूत्रार्थः कः सम्भवति तदुच्यते अग्रे। सप्तम्यन्तात् शूलशब्दात् उखाशब्दाच्च, नाम शूलशब्दः अपेक्षितः सप्तम्यन्तः, सुबन्तादेव तद्धितोत्पत्तिर्भवति इति च वयं जानीमः। अतः सप्तम्यन्तात् शूलशब्दात् उखाशब्दाच्च संस्कृतं भक्षाः इत्यर्थे यत् स्यात्, नाम यत् इति प्रत्ययो भवति इत्यर्थः। सम्यक्। तत्र उदाह्रियते, मूले पश्यन्तु किम् उच्यते। प्रथमम् उदाहरणं शूले संस्कृतं शूल्यं मांसम् इति। तत्र शूलविशेषः लौहस्य शस्त्रविशेषः भवति। तस्मिन् मांसं संस्थाप्य यत् संस्कृतं भवति, यस्य संस्कारः अग्नौ कृतः भवति, मांसस्य परिपाकः यः कृतः भवति, तद् मांसं शूल्यं मांसं भवति। तत्र शूल इति सप्तम्यन्तात् प्रातिपदिकात्, नाम सप्तम्याः तु लुक् भवति खलु, सा समग्रापि प्रक्रिया अस्माभिः ज्ञायते, सुबोधः तु प्रातिपदिकयोः इत्यनेन। अतः शूल इत्यस्मात् तत्र यत् प्रत्ययः संस्कृतं भक्षाः इत्यस्मिन् अर्थे। अतः शूल य भत्वात् लकारोत्तरवर्तिनः अकारस्य लोपः शूल य शूल्य सु अं शूल्यम् इति रूपं सिद्ध्यति। समीचीनम्। अतः अत्र तादृशं मांसं यत् शूले संस्कृतम्, अर्थात् शूले संस्थाप्य संस्क्रियते अग्नौ वा अथवा अन्यत्र वा, आतपे वा अथवा क्वापि वा, तद् शूल्यम् इति भवति। आयुर्वेदे मांसशब्दस्य अन्येपि अर्थाः वर्तन्ते। अस्माकं कन्दमूलादिकं यद् वने भवति, भूमेः अधः भवति, तेषाम् उपरि विद्यमानं त्वक् अथवा यानि फलानि भवन्ति तेषु फलेषु बहिः विद्यमानं
विद्यमानः सुकोमलः भागः अपि मांसपदवाच्यः आयुर्वेदे सङ्कीर्तितः अस्ति। अथवा केचन वनस्पतयः तादृशाः अथवा खाद्यपदार्थाः शाकेषु तादृशाः येषां बहिर्भागे विद्यमानः सुकोमलः भागः मांसपदवाच्यः भवति। यथा अस्माकं शरीरे अन्तः अस्थिनि भवन्ति, बहिः विद्यमानः यः सुकोमलः भागः अस्ति अथवा अन्तः अपि सुकोमलः भागः वर्तते, तस्य कृते वयं त्वक् वा मांसं वा इति कथयामः। एवं तादृशः व्यवहारः मूलकादिषु अपि भवति। समीचीनम्। अतः तेषामपि संस्कारः अग्नौ परिताप्य शूले संस्थाप्य भवितुम् अर्हति, क्लेशो नास्ति। अतः एवं रीत्या अर्थसङ्गतिः एवं रीत्या अपि कर्तुं शक्या। आम्, अत्र तादृशः अर्थः अपि अस्ति एव, तद् न इति न वदामः। कः अर्थः नाम कस्यचित् कुक्कुटस्य छागस्य गोः वा हननं कृत्वा अद्यत्वे यथा लोके कुर्वन्ति एव मांसाहारिणः, तस्य मांसं कस्मिंश्चित् शूलस्य अग्रभागे संस्थाप्य अग्नौ प्रतापयन्ति, अर्थात् तस्य अग्नौ संस्कारं कुर्वन्ति, तत् पक्वं कुर्वन्ति अग्नौ, तत्र पक्वीकरणं विधाय ततः खादन्ति। सोऽपि अर्थः अत्र गृहीतुं शक्यते, न ग्राह्यः सः अर्थः इति नोच्यते, परन्तु अपरोऽपि अर्थः अत्र अस्ति। किञ्च न एतेन अस्माकं शास्त्रेषु वा अथवा तत्र वा मांसाहारस्य उपदेशः अस्ति इति शङ्कनीयं न। एषा तु लोके प्रवृत्तिः यथा दृष्टा जनानां, तैः यथा यथा शब्दाः प्रयुक्ताः संस्कृतभाषायां, तस्य अन्वाख्यानं तावदेव। इदं शब्दान्वाख्यानं न तु विधानम् इति चिन्तनीयं। मांसाहारः नाम प्राणिनां हिंसां विधाय तेषां हननं कृत्वा मांसाहारः अवैदिकः, वेदविरुद्धः। अतः तादृशः भ्रमः तु एतादृशस्थलानि दृष्ट्वा अस्माभिः बुद्धौ न स्थापनीयः। अस्तु, तत्र समन्वयनं कर्तव्यम् इत्यर्थः। अस्तु, अग्रिमम् उदाहरणं व्याख्यात्रा चर्च्यते। उखापात्रविशेष इति मूले उक्तं पश्यन्तु। उखापात्रविशेषः, कश्चन पात्रः भवति, पात्रं किञ्चन भवति, तस्य नाम उखा इति। अग्रे कथयति, पिठरं स्थाली उखाकुण्डम् इत्यमरः। नाम उखाशब्दस्य कोशकारेणापि तत्र पर्यायशब्दाः उक्ताः वर्तन्ते। पिठरं स्थाली उखाकुण्डम् इति अमरकोशकारः कथयति। विशेषेण बुद्धौ स्थापनीयं कश्चन पात्रविशेषः अस्ति, तावदेव। तत्र उखा इत्यस्मात् शब्दात् संस्कृतं भक्षाः इत्यस्मिन् अर्थे यत् इति प्रत्ययः भवति। अतः उदाहरणं पश्यन्तु मूले। तस्याम् अर्थात् उखायाम्, उखाचकात् उक्तमेव पात्रविशेषः। तस्याम् उखायां संस्कृतम् उख्यं भवति। अतः तत्र मया यत्किमपि संस्कृतं नाम यस्य कस्यापि परिष्कारः कृतः, बीजानां वा धान्यस्य वा भक्ष्यस्य कस्यचित् वा पदार्थस्य, भक्षिष्यमाणस्य कस्यचित् वा पदार्थस्य तत्र भर्जनं यदि कृतं तर्हि तत् उख्यम् इति भवति इति अस्मिन् उदाहरणे विशेषः। समीचीनम्। एतावाञ्च अस्मिन् सूत्रे भवति विशेषः। इदानीं वयम् अग्रिमं सूत्रमत्र पश्यामः। अग्रिमं सूत्रं भवति दध्नष्ठक् इति। तत्र द्वे पदे स्तः। दध्नः इत्येकं, ठक् इति अपरम्। तत्र दध्नः इति दधीति शब्दस्य पञ्चमी विभक्तेः एकवचनं भवति। ठक् इति प्रथमा विभक्तेः एकवचनं भवति।
तत्र संस्कृतं भक्षाः इत्यस्य अनुवर्तनं भवति। तत्रोद्धृतममत्रेभ्यः इत्यतः तत्र इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि अत्र अनुवृत्त्या लभ्यते। सूत्रार्थः द्रष्टव्यः। मूले तु साक्षात् अविशेषेण उदाहरणमेव प्रदत्तं। सूत्रार्थः अधुना द्रष्टव्यः। किं कथयति? सप्तम्यन्तात् दधिशब्दात् संस्कृतं भक्षाः इत्यर्थे ठक् स्यात् इत्यर्थः। दधि इत्यस्मात् शब्दात् ठक् इति प्रत्ययः भवति संस्कृतं भक्षाः इत्यस्मिन् अर्थे। अतः दधि ठक् ठस्येकः इत्यनेन ठकस्थाने इगादेशः भवति खलु। अग्रे कथयति, व्याख्याता कथयति अणोपवादः। तदेव उत्सर्गेण यः अण् प्राप्यमाणः आसीत् तस्य बाधः एतेन विशेषेण शास्त्रेण कृतः, अपवादेन कृतः। कथयति दाधिकमिति कथयति ठकि इकादेशे यस्येचिति इकारलोपः। ठकः कित्वात् आदिवृद्धिः किति च इत्यनेन। अतः दाधिक दाधि इक यस्येच इत्यनेन इकारलोपे दाध इक दाधिक इति दाधिकम् इति भवति। अग्रे कथयति व्याख्याता इह दध्नि अधिकरणे संस्कारो लवणादिना भवति इति। नाम दध्नि संस्कृतमित्युच्यते कस्य? भक्ष्यमाणस्य पदार्थस्य। नाम दधि अस्ति अस्माकं सविधे, तत्र लवणमपि स्थाप्यते। संस्थाप्य कश्चन पदार्थः खादनीयः यः, सः पदार्थः तत्र संस्क्रियते। नाम तस्य भुज्यमानस्य पदार्थस्य यः पदार्थः अस्माभिः भुज्यते तस्य दध्नि परिष्कारः क्रियते। तत्र नाम दध्नि मिश्रीकृत्य मिश्रणं कृत्वा दध्ना सह तस्य खादनं क्रियते इति अर्थः न, परन्तु यः पदार्थः अस्माभिः खाद्यते सः पदार्थः तस्मिन् दध्नि अस्माभिः परिष्क्रियते लवणादिना इति अर्थः अत्र अस्ति। अत एव तत्र किमुच्यते दध्नि संस्कृतं। नाम दध्नि यस्य परिष्कारः क्रियते। दध्नि नाम दधि मध्ये तस्य स्थापनेन तस्य अनपेक्षितः गुणः यः अस्माकं कृते नापेक्षितः तस्य निवारणं भवति। आम्, दधि तत्र न भवेत् इत्यपि वयं वक्तुं न शक्नुमः। दध्ना अपि मात्रा तत्र भवितुमर्हति। यथा चिन्तयन्तु, अन्नम् अस्ति, तद् अन्नम् अस्माभिः साक्षात् न भुज्यते, परन्तु तत्र रुचिवर्धनाय वा तस्य स्वादवर्धनाय वा अस्माभिः दध्नि तस्य आदौ परिष्कारः क्रियते, संस्कारः क्रियते, ततः भुज्यते। अतः दध्नि परिष्कृतं तत् संस्कृतं तद् दाधिकम् इति भवति इत्यर्थः। अग्रे कथयति प्राग्वहतेः इत्यत्र नाम ठगधिकारे अग्रे, अयं तु अणधिकारः, अग्रे ठगधिकारः अस्ति। प्राग्वहतेः इत्यत्र तु संस्कृतम् इति तृतीयान्तात् ठग् वक्ष्यते। तेन संस्कृतं नाम दध्ना संस्कृतम्, अत्र दध्नि संस्कृतम् अस्ति, तत्र तेन संस्कृतम् इति वक्ष्यते। तद् ठगधिकारे एव वक्ष्यते। तत् संस्कृतम् इति सूत्रं यदा पठिष्यते तत्र स्पष्टं भविष्यति। संस्कृतं भक्षाः इति एकं सूत्रं, संस्कृतम् इति अपरं सूत्रं। तस्मिन् अर्थे तत्र अग्रे गत्वा वयं तत् पठिष्यामः इति एतां स्पष्टताम् आदौ एव कुर्वन् वर्तते ग्रन्थकारः, व्याख्याग्रन्थकारः इत्यर्थः। संस्कृतम् इति च सूत्रम् अस्माभिः चतुर्थाध्यायस्य चतुर्थपादे तृतीयं सूत्रं तृतीयसूत्रत्वेन पठिष्यते। तत्रापि इदमेव रूपं साधनीयं, परन्तु विग्रहस्य भेदः तावदेव।
तत्र उच्यते तदेव तेन इति तृतीयासमर्थात् संस्कृतम् इत्यस्मिन् अर्थे ठक् प्रत्ययः भवति। दध्ना संस्कृतं दाधिकम् इति तत्र विग्रहः। अत्र तु कः विग्रहः? दध्नी संस्कृतं दाधिकम् इति। दध्नी संस्कृतं दध्ना संस्कृतम् इति ईषद् अर्थभेदः भवति। तेन अर्थभेदेन तत्र तत्र प्रत्ययभेदः अवगन्तव्यः। न प्रत्ययसमानता, अर्थभेदः वर्तते तावदेव। समीचीनम्। इति अयं कश्चन विशेषः एतत् सूत्रगतः। अधुना वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं वर्तते उदश्वितोऽन्यतरस्याम् इति। तत्र प्रथमं पदं वर्तते उदश्वितः, पञ्चमी विभक्तिः वर्तते, एकवचनं चास्ति। अन्यतरस्याम् इत्यत्र सप्तमी विभक्तिः वर्तते, एकवचनं चास्ति। अतः तत्र किं किम् अनुवर्तते तद् द्रष्टव्यम्। दधनष्ठक् इत्यस्मात् ठक् अनुवर्तते। अपि च संस्कृतं भक्षाः इति सूत्रं लभ्यते। तत्र उद्धृतममत्रेभ्यः इत्यस्मात् तत्र इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वमपि लभ्यते। व्याख्याता कथयति ठक् ठक् स्यादिति शेषपूर्णमिदम्, अर्थात् इदं शेषपूर्णं वर्तते इत्यर्थः। कथयति अन्यतरस्याम् इत्युक्तं खलु, नाम पक्षे अण्, नाम पक्षे अणप्रत्ययः अत्र भवति इत्यर्थः। तर्हि सूत्रार्थः अस्माभिः कथं ज्ञातव्यः तदग्रे कथयति। किं कथयति पश्यन्तु। उक्तविषये कः विषयः प्रचलति? तत्र संस्कृतं भक्षाः इति विषयः प्रचलति, वा न वा? तानि च पदानि कुतः कुतः लब्धानि इति वयं जानीमः एव। उक्तविषये अर्थात् तत्र सप्तम्यर्थात् सप्तमी समर्थात् अर्थात् सप्तम्यन्तात् पदात्। परन्तु किं तत् पदम् अथवा कः सः शब्दः सप्तम्यन्तं पदं? सप्तम्यन्तः शब्दः कः? उदश्वित् इति शब्दः। उदश्वित् तकारान्तः भवति, तक्रार्थे प्रयुज्यते। तक्रं पिबामः खलु वयं, तस्मिन् अर्थे उदश्वित् इति शब्दः प्रयुज्यते। उदश्वित् प्रातिपदिकात् संस्कृतं भक्षाः इत्यस्मिन् अर्थे विकल्पेन ठक् प्रत्ययः भवति। विकल्पेन ठक् प्रत्ययस्य विधानं भवति इत्यर्थः। पक्षे अण अपि भवति, नाम एकस्मिन् पक्षे ठक् अपरस्मिन् पक्षे अण इति प्रत्ययद्वयं फलितं भवति उदश्वित् शब्दात्। तत्र संस्कृतं भक्षाः इत्यस्मिन् अर्थे इत्यर्थः। समीचीनम्। इति इदानीं शब्दं स्वीकुर्मः। तर्हि विग्रहः कथं? तत्र उदश्वितास् नैव, तत्र इति सप्तम्यन्तं खलु। तर्हि उदश्विति संस्कृतम् एवं खलु विग्रहः कर्तव्यः। उदश्विति संस्कृतम् इति विग्रहः कर्तव्यः। उदश्वित् ङि इति सप्तम्यन्तात् ठक् प्रत्ययः। उदश्वित् ठ इति लभ्यते। उदश्वित् ठ इत्यवस्थायाम् इदानीम् अत्र यः वर्तते ठ, तस्य स्थाने कश्चन विशिष्टः आदेशः कर्तव्यः अस्ति। तदर्थम् अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। उदश्वित् ठक्, उदश्वित् ठ इति स्थितिं बुद्धौ स्थापयन्तु। इतः अग्रिमा या प्रक्रिया अस्ति सा प्रक्रिया अग्रिमसूत्रपठनानन्तरं स्पष्टा भविष्यति, अग्रिमपाठे च स्पष्टा भविष्यति। सम्यक्।
अद्यतनपाठे तावत् एतावानेव विशेषः अत्र अस्माभिः पठ्यते। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च रक्ताद्यर्थकप्रकरणस्य अयम् अस्माकं क्रमे षष्ठः पाठः समाप्तिं गतः, सम्पन्नतां गतः। अग्रिमपाठे पुनः मिलामः। नमः सर्वेभ्यः श्रोतृभ्यः।